अपि दशवीराः वीरान् द्व्यष्टचतुष्कषष्टिनवका चतुष्षष्टिसिद्धा भवन्ति। वीरावली पंचकम, ब्रह्म वीरावली, रुद्र वीरावली और ईश्वर वीरावली, सदाशिव वीरावली, वीरावली पंचकम, वीरान् द्वश्च वीरावली श्रीमन्मालिनी। तत्र नगारादि नादिफान्ता कलौ युगे अभिन्न योनि मध्ये तु नादिफान्ता कलौ युगे इति कृत्वा ये नकारम आरभ्य फकार पर्यंताः भवन्ति मालिनी मालिनी। और मंत्रराजे उग्रम वीरम महाविष्णु नृसिंहानुष्टुप मंत्रस्य इव श्रीमन्मालिनी मंत्रराज सहिता वंदे गुरोर्मण्डलम्। एवं गुरुपादुकायाः स्मरणे अर्चने तत्र गुरूणां मण्डले आगमिकानां वैदिकानां नहि येषामपि पौराणिकानां नहि केवलम् आगमशास्त्र मर्यादाम् अनुसर्तॄणां मण्डले एतासां देवतानाम् अर्चना भवति गुरुपादुकया सह। तत्र पंचदूती पंचयोन्यम्बानाम् उल्लेखः जातः। अस्य पारमार्थिकं रहस्यम् अत्र चिदगणचन्द्रिकाकारेण महाकविना प्रस्तुतं निगुम्फितम्। येषां तत्तत् आगमरहस्य अवच्छिन्नायाः भगवत्याः स्तवनम् अत्र क्रियते। आगमशास्त्रे परमशक्तिरेका एव परमशिवश्च एक एव। एका परमशिवस्तु एक एव, तत्र परमशिवे सद्वितीयत्वं न भवति। परमशक्ति अपि परमेश्वरेण अविनाभावभूता परमेश्वरस्य स्वातन्त्र्यशक्तिः एव आगमशास्त्रे सर्वथा तत्र तत् सा एव मुख्या मन्यते। सा एका शक्ति। तस्य अवान्तरभेदानाम् अपि भेदः तत्र आगन्तुकं वर्तते। शक्तेरपि शिवेन भेदः आगन्तुकं। तयोः सामरस्यं विसर्गे प्रलये सर्गे तु वैषम्यम्। शिवयोः यः सामरस्यं भवति तयोः सामरस्यं विसर्गे सामरस्ये सति प्रपंच कारणावस्थायां बीजावस्थापन प्रविलापनतस्तानि। बीजावस्थापनं कारणावस्थायां संपूर्णं विश्वप्रपंचं तस्मिन् अव्याकृते प्रविलीनं भवति और प्रविलापनतस्तानि। प्रविलापने तस्यापि बाधः जायते। अक्रमेण तत्र प्रपंचस्य पुनः प्ररोहः तत्र न भवति। प्रविलापनतस्तानि तो विसर्गे प्रलये सामरस्यम् और सर्गे वैषम्यम्। परब्रह्मणि उमाश्लेषतः तत्र ईश्वर्यवती ईश्वरेत्यभिधयैकान्तिक्युपेता स्तुति एकान्तिकी उपेता स्थितिः तस्यैकस्य शिवस्य मायिक गुण प्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षय क्षमतमां मूर्तित्रयीं ताम्नो। एक एव शिवः तस्मिन् ऐश्वर्यवती ईश्वरी परब्रह्मणि निष्कले तत्र सद्वितीयत्वाभावे परब्रह्मणि कश्चित् न भवति। स्वपरभेदावभासः तत्र न भवति। स्वसंविदाकारतया स्वप्रकाशात्मकत्वेन तस्मिन् उमाश्लेषतः शक्तिश्लेषात् शिवायाः श्लेषात् तस्मिन् ऐश्वर्यं मात्रे। आदौ शक्तिः शिवः स्वमहिम्न्यवस्थितः स्वप्रकाशात्मनावस्थितः शक्तिसमावेशात् शक्ति ईषद बहिर्मुखतया भवति शक्तिः। सा एव शक्तिः भवति ज्ञानेच्छा क्रियाचित् परा स्वातन्त्र्य इत्यादि विधौ सा एव ईश्वरदशाम् आपन्ना। तत्र किञ्चित् बहिर्मुख तस्य प्रसरः भवति, बहिर्मुखतया प्रसरः भवति। तो एवं अवान्तरशक्तयः परिमिता अपरिमिता वा। एका शक्तिः प्रमुखा, सा शक्तिः स्वातन्त्र्यशक्ति इति पदवाच्या। यद्वा आनुग्राहिकात्मिका पराशक्ति पदवाच्या सा एव वामा ज्येष्ठा रौद्री अंबिका मध्यम पुरा पश्यन्ति मध्यमा वैखरी इत्यादि रूपेण भेद भेदादि विश्व प्रपंचस्य हेतुभूता। और तस्याः अपि अवान्तर भेदाः परिमिता अपरिमिताश्च भवन्ति। परिमिताः ये आगमशास्त्रे ये
पंच पंचविधा चतुर्विधा त्रिविधा इत्यादि रूपेण या उल्लिखिता सा परिमिता अपरिमिता भवन्ति। तासां संख्या एव न विद्यते। अपरिमिता अपरिमिता नाम तत्र 50 किं वर्तते अनेक कोटि तत्र कोटीनां शक्तीनां ब्राह्म्यादि शक्तीनां ललिता सहस्रनाम नाम्नि अस्य निरूपणं वर्तते। महाचतुष्षष्टिकोटि योगिनी गणसेविता अष्टाष्टकम् आहत्य भवति चतुष्षष्टि महाचतुष्षष्टिकोटि एकैकायाः योगिन्याः चतुष्षष्टि कोटिशः पर्यायाः सन्ति कोटयः सन्ति। तो तान् आहत्य नवकोटयः केवलं चामुण्डायाः एव भवन्ति। एवम् अन्यासां चामुण्डायाः ऐन्द्रियाः वाराह्याः माहे वैष्णव्याः और कौमार्याः माहेश्वर्याः ब्राह्म्याः महालक्ष्म्याः सर्वासाम् अपि तत्तत् कोटिपरिमितान् आहत्य अपरिमिता एव भवति। तो अवान्तरशक्तयः परिमिता अपरिमिता वा एवं रुद्रा अपि बहुधो मिता अमिता वा प्रतिशब्दवाच्या। रुद्राणामपि भवति एको रुद्रः न द्वितीयाय तस्थुः। एकैव रुद्रः भवति और तत्र रुद्रः प्रतिषड्रुद्रः केषाञ्चित् मते कूष्माण्डा इत्यादि नामोपि संख्या भवति। चतुष्षष्टिः रुद्राणां संख्या शतरुद्रीयाः भवन्ति। शतरुद्राः शतरुद्रीयं तस्मिन् एकशतरुद्राणां भवति ये प्रलयस्थायिनः भवन्ति। कूष्माण्डाः शतरुद्राः शतरुद्रीयाः ततोपि अधिकाः भवन्ति। असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेषां सहस्रयोजने प्रधन्वानि तन्मस् ते भवन्ति असंख्याता सहस्राणि। असंख्याता नाम अपरिमिता अपरिमिता एव अमिता। तो एवं अपरिमिता शक्तयः मिता शक्तयः अपरिमिता रुद्राः मिता रुद्राः ते पतयः सिद्धाः मिता अमिता व सिद्धत्वमापा आप्ताः जीवा अपि एवं अपरिमिताः भवन्ति। जीवाः तत्र प्रलयकलाम् आरभ्य विज्ञानकलाः मंत्रा मंत्रमहेश्वरा शिव शक्ति अंडजा शांभवाः एवं येषां शांभव अंडजा शांभवाः इति पर्यन्ता अष्टौ कोटयः सन्ति। तो ते सिद्धत्वम् आपन्न जीवानां विबाहवः बप्यः पुट्यः कोटयः सन्ति। प्रलये अद्वैरूपे शिवशक्तिद्वैतरहिते तयोः सामरस्यापन्ने स्वरूपे लयः भवति। सर्वे तु अद्वयस्य रूपस्य प्रागुक्तद्वैतात्मना उन्मेषे जायमाने प्रागभवीय मातृसमाराधन समुपार्जित सुकृत प्रभावे मातुः समाराधनेन यत् पुण्यं भवति मातुः समाराधनजन्य पुण्येन किं भवति मातुः स्वरूपस्य परिज्ञानं भवति। उतैनं उतो तस्मै तनवं विशस्रेजायि व पत्योषति सुवासाः उत त्वापष्टन् ददर्शम एनं भगवत्या विमर्शात्मिकायाः सर्वव्यापिकायाः सन्निकृष्टायाः सत्याः अपि दर्शनं सर्वेभ्यः न शक्यते। सा एव यत्र प्रसन्ना तत्रैव स्वात्मानं आविष्कुरुते। यमैवैष बिभ्रणुते तनुं स्वां तेनैव लभ्यत एष आत्मा। तत्र भगवत्या एव तो तत् स्वयं न भवति किन्तु प्रागभवीय मातृसमाराधन समुपार्जित सुकृत प्रभावेण चण्डीपाठः प्रत्यहं क्रियते। तत्र किं लिखितम् समाप्तिर्न च पुण्यस्य समाप्ति किम् एक वर्तते तत्र फलाध्याये त्रयोदशमे द्वादशमे वा त्रयोदशमे स्वामीजी त्रयोदशमे भवति। समाप्तिर्न च पुण्यस्य नेतेषां दुष्कृतं किंचित् दुष्कृतोत्थान चापदा भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्।
तत् पुण्यस्य समाप्तिर्न भविष्यति। कथम यतो हि भगवती स्वयमेव कर्म धर्म निलया। पृथ्वीधराचार्यः लिखति यत् कर्म धर्म निलया प्रवदन्ति तज्ञा यज्ञादिकर्मम् अखिलं सकलं त्वयैव। तो तत्र कर्म धर्म निलया अपि भगवती एव, तस्य फलप्रदात्री अपि भगवती एव। तो तस्या समाराधनेन फलादिकं मञ्जसैव तत्र आराधकस्य वासनारूपं फलं वितरति। अतएव तत्र प्राग्भवीय मात्र सम तस्य तज्जन्यं सुकृतं तस्य पुण्यस्य समाप्तिः न जायते। अक्षय्यं पुण्यं भवति। यथा चातुर्मास्यादिनः सुकृतं अक्षय्यं भवति, एवं मातुः आराधकस्य अपि पुण्यम् अक्षय्यं भवति। तस्य प्रभावेन मातृलक्षणप्राप्ताः तत्र मातुः आदौ मेयकोटौ प्रविष्टः, परप्रमात्र शून्य प्रमात्र कोटौ प्रविष्टः सीदमानः। परमार्थतः शिवः सन्नपि परिचिन्नः कर्ता भोक्ता सुखी दुखी संसारी इति महत् आपदि निमग्नः भवति जीवः। मातुरुपासनया मातृलक्षण प्राप्ताः, मातृलक्षण प्राप्ताः यद्वा मातृसद्भावं प्राप्ता ते किं भवति भेदकृत पापकृत भवेत्। स तु देव्याः एव रूपं भवति। तर्हि प्रातः काले शाक्तेभ्यः श्वः भूते एवं स्मर्यते प्रातः स्मरणे अहं देवी न चान्योस्मि ब्रह्मैवाहं न शोकभाक् आवयोरन्तरं देवी नश्यतु आज्ञा बलात् तव। श्वः भूते सर्वेभ्यः शक्ति उपासकेभ्यः एवं प्राप्स्यते। तो अतएव मातृभावं प्राप्तः मातृलक्षण प्राप्ताः मातुः सह ऐक्यं प्राप्तः। अहम देवी न चान्योस्मि इति आकारकः मातृलक्षणः। यद्वा मातृलक्षणं प्राप्ताः मेयकोटौ निपतिताः मातुः आराधन जन्यसुकृतेन मातृलक्षणं प्राप्ता अर्थात शुद्धत्वे प्रविष्टः शुद्ध विद्या ईश्वर सदाशिव शक्ति शिव कोटौ प्राप्तः तत्तदधिकारान् बिभ्रति। तेषां च जागृत स्वप्न सुषुप्ति तुरीयावस्था भेदेन चतस्रो अवस्था भवन्ति। ये मातृलक्षणं प्राप्ताः त एव मातृका जागृदादीनां साक्षित्वं तेषां भवति। नो चेत् सर्वो जनः सुप्यति। स्वप्ने जागृति वा येष पुरुषो माया परिभ्रामितः। ये मायया पुरुषः कदाचित् स्वपिति कदाचित् स्वप्नान् पश्यति कदाचित् जागृतावस्थायां व्यापारेषु प्रवृत्तः भवति बहिर् स्कूल पदार्थान् गृह्णाति। तो तत् मायया परिभ्रामितः घटीयन्त्रादिवत् अशक्तः सन् चतुर्षु अवस्थासु त्रिसृषु अवस्थासु स तु भ्रम्यमाणः। किन्तु यह मातृलक्षण प्राप्तः सा जागृतादिभ्यः जागृत स्वप्न सुषुप्तीनां साक्ष्यभूत्यै नमो नमः इति दिव्याः मंत्रेषु आगच्छति। जागृतावस्थायाः साक्षित्वं यो जागरे बहिरनुक्षणमर्थितो स्मृतिवृत्तिम् अवलम्ब्य मृत्यन्वयात् त्रिगुणवृत्ति दृगिन्द्रियेष इन्द्रियाणाम् ईश्वरः सन् स जागृतादीनां विलक्षणः तेषां विलक्षणः साक्षी जागृतादि प्रपञ्चः यत् प्रकाश्यते तेभ्यः विलक्षणः साक्षी चिन्मात्रोऽहं सदाशिवः इत्याकारकाः तस्य ज्ञानं जायते। स्वप्नावस्था प्रलये सुषुप्ति एतेषाम् अवस्थानाम् अत्र भवति बाल्यादिष्वपि जागृतादिषु तथा सर्वास्वस्थास्वपि व्यावृत्ता स्वरोवर्धमानमहमित्यन्तः स्मरन्तस्य अहमहम् इत्याकारकः यज्ञानं यो जागरे बहिरनुक्षणमर्थितो थान् इत्यादि तत्र जागृतावस्थायाः साक्षी स्वप्नावस्थायाः साक्षी सुषुप्त्यवस्थायाः साक्षी जागृतावस्थायाः अभिमानी सुषुप्तावस्थायाः अभिमानी स्वप्नावस्थायाः अभिमानी अपरः भवति जागृतावस्थायाः साक्षी सुषुप्तेः सुषुप्त्यवस्थायाः साक्षी स्वप्नावस्थायाः साक्षी। तो सतु साक्षी एतान्
तत्तत् अवस्थान न प्राप्नोति। अस्मदादि तत्र अन्वयव्यतिरेकरीत्या एतस्य अवस्था तु तादात्म्यं न भवति। यतोहि शैवागमिकाः जागृतादिप्रपञ्चं स्वप्नादिप्रपञ्चं सुषुप्तिप्रपञ्चं सत्तया प्रतिपादयन्ति। अत एव तत्र एतेषु तुरीयस्य त्रिषु तैलवत् त्रिषु चतुर्थः तैलवदासीत्। यः चतुर्थः तुरीयः जागृतादिषु तैलवत् आसीत् च, यथा तैल इत्यादि शेकेन तैलं सर्वं व्याप्नोति, एवं तुरीयेन सुषुप्ति अवस्था, स्वप्नावस्था और जागृत अवस्था, तुरीयातीता अवस्था भवति। जागृतादीन अपेक्षा भवति चतुर्था तुरीया। यत्र तुयेन चतुर्थावस्थां तुरीयं जागृतादीन् निरपेक्षेणैव अक्रमेणैव यदानीं तुरीयः भाव्यते तदानीं स एव तुरीयः भवति, तुरीयातीतः। तत्र भवति मोक्षः। तो सर्ग विसर्गे सर्गे जागृत अवस्था सृष्टिकाले प्रसर प्राधान्यात् और विसर्गे अर्थात संहारे सुषुप्ति ही, उभयोः संधिस्थाने स्वप्नावस्था और एभ्यः अतीतः मोक्षावस्था इति प्रसिद्धम् आश्रित्य मातरं स्तौति। इदानीं जागृतादि अवस्था रीत्या भगवत्या निरूपणं क्रियते। अत्र स्तुतिः भवति भगवत्याः पारमार्थिकं रहस्यं, परमार्थता भगवत्याः यत् स्वरूपं भगवत्याः अनुग्रहीतेभ्यः योगिभ्यः अधिगम्यते, तत् स्वरूपं पुरस्कृत्य भगवत्याः स्तवनं करोति महाकविः। जागरा मुखचतुष्पदाद्वयो मेष संस्फुरित मातृलक्षण निर्द्वया गतिर्महाखगे द्राक्तवाम्बपति सिद्धमंडली। ये दूतरी आदि पंत पद्मयोनि शंखयोनि ये आभिः समाश्लिष्टः येषां सिद्धानां पुरावर्णनम् आसीत्, तेषां स्थितिः कुत्र भवति। पातञ्जलिरीत्या तु मूर्धा ज्योतिः संयमात् सिद्धदर्शनम्। षण्मासपर्यन्तं यदि कश्चित् सहस्रारे पदमे द्वादशान्ते वा ज्योतिस्वरूपं प्रत्यगात्मानं प्रत्यगचैतन्यं ध्यायेत, ते सर्वेऽपि सिद्धाः तस्य पुरतः आविर्भवन्ति। दिव्यौघाः सिद्धौघाः मानवौघाः सर्वे तेषां प्रत्यक्षगोचराः भवन्ति। अन्येभ्यस्तु पुस्तके पठितं, कथायामेव तेषां वृत्तान्तं श्रुतं, किन्तु ते सम्भाषयन् अव्यक्तलिङ्गिनं दृष्ट्वा सम्भाषन्ते मरीचय। अव्यक्तलिङ्गिनः भवन्ति अव्यक्तात् परतरे ये स्वात्मानं भावयन्ति, ताते तत्र स्थितेभ्यः ते सिद्धाः सम्भाषयन्। बहु निगूढम् आगम रहस्यं यत् अन्येभ्यः अन्यथा अधिगन्तुं न शक्यते, ते अंजसैव तस्मै ज्ञापयन्ति। तो अत्र महाखगे द्राक्तवाम्बपदिसिद्धमण्डली, ये महाकाशे चिदाकाशे चित्तादस्थूलाकाशः पंचीकृत सूक्ष्माकाशः अपंचीकृत पंचमहाभूतानां पंचीकृत पंचमहाभूतानाम् आकाशः स्थूलाकाशः पंचीकृत पंचमहाभूतानां सूक्ष्माकाशः अंतःकरणादि अनवच्छिन्नः भवति चित्ताकाशः। तस्यानन्तरं भवति चिदाकाशः। यत्र चिरगगनचन्द्रिकायाः अस्माभिः परिशीलनं क्रियते चिदाकाशः, ततोऽपि परतरः भवति महाकाशः। तस्मिन् महाखगः महाखगे हे महाकाशे तस्मिन् महाकाशे चिदगगने चिदगगनात् सूक्ष्मतरे महाकाशे यत्र तव अवस्थितिः, तस्मिन् हे अम्ब सिद्धमण्डलीः आविर्भवति।
तवाम्बपति सिद्धमण्डली सिद्धमण्डल्याः तत्र अवस्थितिर्भवति यद्वा तत्र सिद्धमण्डल्याः आविष्कारः भवति इति वाक्यशेषः। जागरामुखचतुष्पदा अद्वयः तत्र अद्वयः अत्र किमपि शाङ्कराद्वैतमतात् अजातवादसिद्धान्तम् आदाय अपि केचित्सु श्लोकेषु एतेषां सुष्ठुसङ्गतिः लगति। अन्यथा गृह्णतः स्वप्नो निद्रा तत्त्वमजानतः विपर्यासे तयो क्षीणे तुरीयं पदमश्नुते। अन्यथा गृह्णतः स्वप्न तत्र परमार्थदृष्ट्या अन्यथा ग्रहण सामान्यात् जागृतावस्था स्वप्नावस्थात्यनयोः भेदः नास्ति। स्वाप्य व्यतिरिक्त मेय पदार्थेषु प्रसक्त्या तत्र भवति अन्यथा ग्रहणम्। सुषुप्त्यवस्थायाम् अग्रहणम्। यदानीम् अग्रहणं न भवति अन्यथा ग्रहणं न भवति विपर्यासे तयोः क्षीणे तत्र विपर्यासे क्षीणे जागृत स्वप्न सुषुप्ति जागृत स्वप्न सुषुप्ति जागृत स्वप्नयोः विपर्यासे क्षीणे सुषुप्त्यवस्थायाम् अग्रहणस्य क्षये सति तुरीयं पदमश्नुते। तो जागरामुख चतुष्पदा अद्वयोन्मेषः तदानीं भवति अद्वयस्य उन्मेष। यद्यपि यत्र आगमे तत्र अन्वयव्यतिरेकः न स्वीक्रियते तथापि अत्र तुरीयातीतयोः वैशिष्ट्यं विवीक्ष्य इतरासाम् अवरत्वम् अत्र भवति। तो बहिर्मुख तत्र प्रसरः भवति। तो जागरामुख आमुखः जागरः मुखः येषां तेषां जागरस्वप्न तुरीय सुषुप्ति तुरीय एतेषाम् अद्वयस्य यत्र उन्मेषः स्फुरति उन्मेष तेन मातृलक्षणा यः उन्मेषः निर्द्वया द्वयगतिर्महाखगे निर्द्वयः अर्थात द्वैत निर्गतः द्वैतं यस्मात् निर्द्वय अद्वयः स्वरसतोऽपि अद्वैतम्। द्वैत अर्थात जागृत स्वप्न सुषुप्ति दशा संबंधी द्वैतम यतः निर्गतम तन्निर्द्वयम् और अद्वयम स्वतः स्वसंविदाकारतया यत् स्वप्रकाशात्मनावस्थिति अद्वया स्वरसतोऽपि अद्वया गतिः तस्मिन् महाखगे परमाकाशे यद्वा महाखगे यत्र सप्तमी अपि शक्यते और संबुध्यन्तम् अपि अस्य अर्थः सम्यक् लगति। महाखगे द्राक् तवाम् पति सिद्धिमण्डली। हे अम्ब तव पतीनां पतयः भवन्ति अस्य ऊर्ध्वं मंत्रपतयः एतेषां पतीनां सिद्ध्यमण्डलिः पतयः भवन्ति विद्योर्धदशायां पतयः भवन्ति येषां पतीनां सिद्धानां सिद्धापि जीवा एव ते मातुः उपासनादि मातुः कृपया मातुः अनुग्रहीताः ते सर्वे सिद्धभावं प्राप्ताः जीवा एव सिद्धाः तेषां मण्डली तत्र निवसति। सिद्धानां मण्डली जयति सिद्धानाम् ओवल्लयः गुरूणाम् ओवल्लयः इति महेश्वरानन्दनाथः लिखति। सिद्धानाम् ओवल्लयः सन्तयः मानव दिव्यौघाः सिद्धौघाः मानवौघाः येषां मण्डली इति भवति। यथा महात्मनां मण्डली भवति अग्रे अग्रे मण्डलेश्वरः तस्य कृते महामण्डलेश्वरः पश्चात् मण्डलेश्वरः तस्य दस्तात् श्रीमहन्ताः अनन्तरं महात्मानः एवमेव चिदाकाशे महाकाशे अपि सिद्धानां मण्डली भवति। तो ते सर्वेपि मातुः प्राग उपासना बलात् जन्य सुकृते नैव मातृभावं प्राप्ता अतएव तव इति विशेषणम्। तवाम्ब पति सिद्धमण्डली।
एयम्बो महाखगे महद् गगनं चिद्गगनं तद्गते अत्र चिद्गगनात् अपि परे महाकाशः भवति इति उपरि तने एकस्मिन् श्लोके उल्लिखितम्। प्रलयकाले द्राक् झटिति तमनिर्द्वयाद्वयगतिर्निर्द्वयम्। निर्द्वयः शिवयोः भेदः अपगतः यत्र निर्द्वयम्, निर्गतः निर्गतं द्वैतं यत्र तत् निर्द्वयः और अद्वयः स्वभावतोऽपि अद्वयः सद्वितीयत्व श्लेषवर्यत्वम् अद्वयत्वम् तत्र निर्द्वयं शिवशक्तिद्वैतरहितं यदद्वयं शिवशक्तिसामरस्यापन्नं रूपं तस्मिन् गतिर्लयः प्राप्तिर्यस्याः सा तथा भूता पतिसिद्धमण्डली पतया रुद्रा सिद्धाश्च ये तेषां मण्डलीः। अत्र पत्युः इति पति इति पदेन तत्र पाशमुक्ताः पतयः तत्र भवन्ति विद्योर्थाः तत्र स्थितानां पति इति संज्ञा भवति और पशवः तत् त्रिगशास्त्रे तो पतिः इति एवमेव परिभाष्यते। पशवः भवन्ति मायाधस्तनीयाः कञ्चुकनिबद्धाः ते भवन्ति प्रकृतेरधस्तात् और ते भवन्ति पत्युः अस्य सूत्रस्य अपशुमातरः पशुमातरः अपशुशक्तयः अस्य सूत्रस्य व्याख्याने पशवः भवन्ति मायाधस्तनीयाः अपशवः भवन्ति पतिः। सा एव पत्युः शक्तयः स्मृता इत्यपि शैवागमिके त्रिगशास्त्रे प्रसिद्धम्। पतीनां मण्डली अत्र पतयः रुद्रा इति लिखितं। रुद्राः तत्र एकरुद्रम् आरभ्य शतरुद्र्य और अपरिमितरुद्रपर्यन्ता ये सिद्धाः सन्ति तेषां मण्डली इत्यपि अर्थः समीचीनः। सर्गकाले अद्वयोन्मेष संस्फुरितमात्रलक्षणा अद्वयस्य प्रागुक्तस्य रूपस्य य उन्मेषः शिवशक्तिद्वैतात्मना वैषम्यस्याविर्भावः तेन संस्फुरितं सम्प्राप्तिपूर्वकं ज्ञानं मातृलक्षणं मातृभावो यस्याः तथा भूता समुत्पद्य जागरामुख सुषुप्ति जागरामुख चतुष्पदा जागरामुखानि जागराणादीनि तुरीयान्तानि प्राङ्निर्दिष्टानि चत्वारि पदानि प्राप्तव्या अवस्था विशेषा यस्याः सा तथा भूता भवति। यद्वा अर्थान्तरूहे अवान्तर शक्तिपतीनां पशुपतीनां वा रुद्राणां सिद्धानां च जागृत स्वप्न सुषुप्ति निर्विकल्प समाधिरूप तुरीयावस्था उपन्यासमुखेन मोक्ष प्राप्तिं सूचे। तत्र मोक्षः उपरि उक्तं व्याख्यात्रेण जागर भवति सर्गः सुषुप्तिर्भवति प्रलयः और स्वप्नः भवति तयोः संदेस्थानं तुरीयाः भवति मोक्षः। तो एवं समाधिरूप तुरीयावस्था उपन्यास मुखेन मोक्ष प्राप्तिं सूचयन् मातरं स्तौति एवं व या जागरा मुख चतुष्पदा जागरा मुखानि तुरीयान्तानि चत्वारि पदानि अवस्था यस्या सा तथा भूता मुखम उपलब्धि स्थानम्। जागरामुखानि तुरीयान्तानि चत्वारि पदानि यस्य चत्वारि वाक् परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिण गुहात्रीणि नीतानि गयन्ति। चत्वारि वाक् परिमिता पदानि तत्र अवस्था चतुष्टय परोपि अर्थः कैश्चित् कृतम्। ये मन्ये उबटमहिधराभ्याम् एवं विधो अर्थः कृतं चत्वारि वाक् परिमिता पदानि इत्यस्य। पतिमण्डली पतीनां सिद्धानां च मण्डली सा जागत स्वप्नयोः सविकल्प समाधो द्वयोन्मेष संस्फुरित मातृलक्षणा द्वयस्य शिवशक्ति द्वैतस्य च य उन्मेष आविर्भावः तेन संस्फुरितं प्रकाशितं मातृलक्षणं शक्तिस्वरूपो मातृलक्षणं मातुः सद्भावं प्राप्नोति। मातृलक्षणं पुरा उपास्ति फलं मातृलक्षणं प्रोक्तं तत् मातृलक्षणं कीदृशं भवानी त्वं दासे ये किं वर्तते भवता स्मर्यते ये कः वर्तते अत्र त्रिपाठी जी
भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवी मुकुंद ब्रह्मेन्द्र स्फुट मुकुट नीराजित पदा स्फुट मुकुट नीराजित पदा। जो भगता भवानी, हे भवानी, त्वं भवानी त्वं दासे मयि वितर दृष्टिं सकरुणां दृष्टिं मयि वितर इति स्तोतुं वाञ्छन् भवानी इति मात्रम् उक्ते सति एव भवानी त्वम् इति उक्ते भगवती तं भक्तं निज सायुज्य पदवीं प्रयच्छति। अर्थात त्रिदेवेभ्यः पंचदेवेभ्यः अपि उपरि यत् भगवत्याः पदं वर्तते तं पदं प्रापयति। तो इत्येव भवति मातृस्वरूपं मातृलक्षणं स्वरूपम्। एवं भूता सती मातृस्वरूप संस्फुरण प्रभावेण समुपजायते निर्विकल्पे समाधौ द्रागेव झटित्येव तव त्वत्संबंधिनी महाखगे महत् खचित गगनम तदगते शिवे निर्द्वया द्वयगति निर्द्वयम् शिवशक्ति सामरस्यात्मकं तस्मिन् गतिः लयो यस्याः सा तथा भूता भवति। निर्विकल्प समाधि अभ्यास क्रमेण सिद्धे निर्विकल्पे सद्यो मुच्यत इति भाव। तो अभ्यास क्रमेण सिद्धे निर्विकल्प समाधि अभ्यास क्रमः भवति। तो निर्विकल्प समाधि अयमेव हि ते बन्धः समाधिं मनुतिष्ठति। अष्टावक्रः जनकाय उपदिशति समाधि कथं भवति इति जनकेन पृष्टे सति अष्टावक्रेण उक्तम् अयमेव हि ते बन्धः समाधिं मनुतिष्ठति। समाधिः नाम भवति समाधानं तत्र निर्विकल्पे तत् समाधौ निर्विकल्प सविकल्प इति विभागः न भवति। निर्विकल्प समाधि अभ्यास क्रमेण तत्र सविकल्पः सन् निर्विकल्प समाधि तत्र वृत्ति विसर्जनादि पूर्वकं निर्विकल्प समाधि अभ्यासं कुरुति। व्युत्थान संस्कार निरोध पूर्वकं समाधौ स्थातुमिच्छति तद्भवति। तत्र तु प्रयत्नापेक्षा पुरुष व्यापार पुरुष प्रयत्नापेक्षा तत्र भगवत्याः किम् आसन्न संवेगेन संवेगस्य तत्र किं प्रयोजनं। किन्तु अभ्यासक्रमेण निर्विकल्प सविकल्पे अभ्यासः सविकल्पः भवति अभ्यासः निर्विकल्पे अभ्यासादिकं न भवति। निर्विकल्पे सद्यो मुच्यत। तो तत्र निर्विकल्पः भवति स्वरसतोपनिर्विकल्पः तत्र आत्मनि विकल्पादीनाम् एकान्ततः अभावात् आत्मनि न भवति। सविकल्पस् निर्विकल्पस्य सविकल्पः न कदाचित् भविष्यति न भूतो न च संभवी। निर्विकल्प समाधौ अभ्यासः भवति तत्र अभ्यासेन यद् ज्ञायते तद् भवति निर्विकल्पः इति योगीषु केचन शाक्तोपाय पराः एवम् उच्यते। निर्विकल्पः भवति शाम्भवोपाय अकिञ्चित् न ध्यायतो न जपतो स्याद् यस्या विधिपूर्वकम् एवमेव शिवाभासः तं नुमः भक्तिशालिनो। ये उत्पल देवाचार्याः कथयति न ध्यायतो न जपतः तत्र निर्विकल्पे ध्यानं जपः ध्याना मनोव्यापार तच्चकार करण तत्र अभ्यास एव तत्रापि उपाय निरुपाये तत्र भवति उपायः निर्विकल्पे न भवति। तो निर्विकल्पस्य अभ्यासः न भवति सविकल्पस्य अभ्यासः भवति। तो सविकल्प समाधिम् अभ्यस्य निर्विकल्पे याति यदि यदानीं प्रवेशः भवति तस्य भवति मोक्षः। ये अर्थान्तरः हृदयं कुण्डलिन्याः परिवृतम् इति तत्र स्थितं मनोऽपि यया परिवृतम् इति व्यवह्रियते। तत्र मनसि सर्गादौ स्वरचतुष्टयम् ए औ ऐ औ इति एतद् रूपं स्थितं तच्च चतुष्टये जगत्क्रमः समवस्थितः। तस्य जगत्क्रमस्य व्यक्तितः प्रभृति गोपकः शक्तेरवतारो विष्णुः स चापि मातुः स्तेन रूपेण प्रथारूप एव इत्यागमिति स्थितिम् उपवर्णयन् मातरं प्रवणीकरोति।
तत्र साम्वते प्रथा तत्र अवतारादीनां विष्णोरवतारः कुण्डहित स्वरचतुष्टये स्थितो व्यक्तितः प्रभृतियो जगत्क्रमः तस्य गोपकः उदग्रवैभवो योऽवतारः इह साम्वते प्रथा। तो देवी एव एकः उपनिषद वर्तते। या देवी यस्य यस्य विष्णुः तस्मै तस्यै नमो नमः। तत्र शिव एव भगवती एव विष्णुरूपेण परिणता, ईश्वराकारेण परिणता। ततः ईश्वरः किं मुनीनामप्यन्तः हरिस्वामाराध्य प्रणतजन सौभाग्य जननी पुरा नारी भूता पुरुरपिमपि क्षोभमनयत्। तो पुररिपोः भगवतीम् आराध्य भगवती भावं प्राप्तः विष्णुः वस्तुतः शिवैव वस्तुतः विष्णुरेव शक्तिभावं प्राप्तः विष्णुरेव शक्तिभावं प्राप्तः ईश्वरः सा एव शक्तिः। तो अत्र तद्रूप प्रथा एव योऽवतार इह साम्वते पठ्यतां। कुण्ड हृत् स्वरचतुष्टये स्थितौ कुण्डहृत्स्वरचतुष्टये स्थितौ व्यक्तितः प्रवृत्तियो जगत्क्रमः व्यक्तितः प्रवृत्तियो जगत्क्रमा तस्य गोपक उदग्रवैभवो तस्य गोपक उदग्रवैभवो योऽवतार इह साम्वते प्रथा। योऽवतारिह साम्बते प्रथा। यह उदग्रवैभवा गोपकः विष्णुः योऽवतार अत्र अवतार इति पदेन इह साम्वते प्रथा। अत्र ललिता सहस्रनामसु पार्थ कराङ्गदिनकोत्पन्न नारायण दशाकृति एक नाम आगच्छति न वा? आयति स्वामी चरण। तो अत्र अवतारः इति तत्र जातीयदेशे एकवचनम् अवतार इति दशानाम् अवतारः। यः अवतारः विष्णोः दशधा यः अवतारः भवति हे अम्ब ते प्रथा तत् स तु अवतारः तव एव प्रथा तव एव विस्तरः। तत्र अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विदायिने चिदानंद घन